नमो नमः अस्माकं स्थितप्रज्ञस्य लक्षणम् इत्यस्य विषये आलोचना चलति, समीक्षणं चलति, विचारविमर्शः चलति। सत्यमेव स्थितप्रज्ञः कीदृशः अद्भुतः व्यक्तिः वर्तते, यः परमात्मनः समीपे गच्छति, यः स्वकीयं मनः नियन्त्रितं करोति, यः आत्मनि सन्तोषं लभते, एतादृशः सः अस्ति। तस्य सर्वे कामाः निलिप्ताः भवन्ति। एतादृशः स्थितप्रज्ञः बहु कार्यं कर्तुं शक्नोति। एकस्य आत्मनः उद्धारः स्थितप्रज्ञस्य बहूनां गुणानां समवायत्वेन भवति। एतत् कष्टकरं सत्यं, गुणानां विकसनं कस्यचित् मनुष्यस्य कृते अतीव कष्टकरं भवति, परन्तु यः गुणानां विकसनं करोति, आत्मनः संयमनं करोति, एकाग्रतया आत्मानं संयम्य यः कर्म करोति, सः महान् वर्तते। एतादृशः आत्मनः सङ्ग्रहं कृत्वा, आत्मनः संयमं कृत्वा यः चलति, सः जीवने सुखम् एव लभते। अतः परमार्थेन कथितमस्ति, इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हरति प्रज्ञां वायुर्ना भूमिवाम्भसि वायुर्ना भूमिवाम्भसि। दृश्यते नौका कथं सागरे चलति, नद्यां चलति, जलाशये चलति। नौका यदा चलति, यदि हि वायोः प्रवाहः अधिकः वर्तते, तदा नौका शीघ्रं शीघ्रं चलति। नावस्य सञ्चालने वायोः महत्त्वं भूमिका वर्तते। चिन्तयन्तु, नौका कश्चित् पश्चिमदिशं प्रति चलति, किन्तु वायोः प्रवाहेण स पश्चिमं प्रति चलितुं न शक्नोति, स पूर्वं प्रति पूर्वदिशं प्रति चलति। अनेन लक्ष्यं प्राप्तं न भवति। पवनः प्राबल्यात् मनुष्यस्य यद् गन्तव्यम् अस्ति तत् बाधाप्राप्तं भवति। मनसः एवं लक्षणं भवति। यदा मनः नियन्त्रितं न भवति, तदा मनः इन्द्रियाणां दासः भवति। इन्द्रियाणां दासो भूत्वा अत्र तत्र चलति। अयं मनुष्यः अन्यमनस्कः कथ्यते। तस्य मनः स्थिरं नास्ति, इन्द्रियाणां दासः भवति, इन्द्रियस्य दासः भवति। यदा मनः एकस्य इन्द्रियस्य दासः भवति, तदा तस्य अनुधावनं करोति। अन्यः मार्गः तेन न दृश्यते, तेनैव मार्गेण गच्छति। यदा इन्द्रियस्य
विषयः गच्छति। यः इन्द्रियस्य विषयस्य दासः भवति तस्य मुख्यं लक्ष्यं बाधा प्राप्यते, सः प्राप्तुं न शक्नोति। अतः नौकायाः उदाहरणं दीयते। नौका यथा पवनेन कुत्र कुत्र गच्छति स्वं लक्ष्यं प्राप्तुं न शक्नोति, तथैव यस्य मनः अनुशासितं नास्ति, निगृहीतं नास्ति, यः अन्यमनस्कः अस्ति, स इन्द्रियाणाम् इन्द्रियस्य दासो भूत्वा अथवा इन्द्रियाणां दासो भूत्वा अत्र तत्र भ्रमति। कथनस्य अभिप्रायः अयमेव अस्ति यत् इन्द्रियाणां यः दासः भवति, इन्द्रियस्य यः दासः भवति, तस्य लक्ष्यम् उचितं न भवति। स लक्ष्यं विहाय कुत्र कुत्र पलायते, यथा एव पवनेन प्रबलेन पवनेन नौका लक्ष्यं विहाय कुत्र कुत्र चलति। अत्र नौकायाः उदाहरणं दीयते। यथा नौका स्वलक्ष्यं न प्राप्नोति, तथैव मनुष्यरूपी नौका स्वकीयं लक्ष्यं न प्राप्नोति, यतोहि तस्य मनः चलितं वर्तते, इन्द्रियाणाम् अनुधावनं करोति अथवा इन्द्रियस्य अनुधावनं करोति। अतः इन्द्रियस्य वृथा अनुधावनम् अस्माभिः न कर्तव्यम्, मनः संयमितं कृत्वा अग्रे एव गन्तव्यं। यस्य मनः अनुशासितं नास्ति तस्य लक्ष्यं बहु दूरे वर्तते, स लक्ष्यं प्राप्तुं न शक्नोति। अतः अस्मिन् श्लोके नौका पवनेन यथा प्रचलिता भवति, तथैव मनः इन्द्रियस्य पश्चादेव प्रचलति, मनः इन्द्रियम् अनुसरति, मनसः स्वकीयः गतिः न भवति, मनसः स्वकीयगतिर्न भवति, मनुष्यः सर्वं विस्मृत्य इन्द्रियस्य सुखस्य पश्चात् अनुधावनं करोति, तस्य लक्ष्यं भ्रष्टं भवति, एवं न भवितव्यं। यः स्थितप्रज्ञः भवति तस्य मनः नियन्त्रितं भवति, स्थितप्रज्ञस्य मनः नियन्त्रितं भवति। यदि मनः नियन्त्रितं न भवति तदा स बहु दुःखं प्राप्नोति, लक्ष्यं न प्राप्नोति। अतः स्थितप्रज्ञः स्वकीयं मानसं निग्रहणं कृत्वा संयमनं कृत्वा अग्रे एव गच्छति, तस्य दुःखं न भवति, सः लक्ष्यं प्राप्नोति। अत्र नौकायाः अत्र नावश्य उदाहरणं दत्तम् अस्ति। अस्माभिः नाव इव अलक्ष्यं न प्राप्तव्यम्, अस्माभिः मनः नियन्त्रितं कृत्वा अग्रे गन्तव्यं, स्वकीयं लक्ष्यं पूरयितव्यम् इति। अतः अस्मिन् श्लोके यत् कथितम्, इन्द्रियाणां हि चरता यन्मनो नो विधीयते तदस्य हरति प्रज्ञा वायुर्ना बमिवाम्भसि। इन्द्रियाणां वृथा
अनुगमनम मनसः कृते दुःखदायकं भवति, अतः एवं न कर्तव्यम्। इन्द्रियाणां नियमनं कृत्वा संयमनं कृत्वा अग्रे गन्तव्यम्। वयं स्थितप्रज्ञाः भवितुं चेष्टां करिष्यामः। स्थितप्रज्ञा एव सुखी भवति, आनन्दितो भवति। वयं स्थितप्रज्ञा वयं स्थितप्रज्ञाः भूत्वा स्थितप्रज्ञाः भूत्वा एव अग्रे गन्तव्यम्। इदम् अस्माकं लक्ष्यं वर्तते, तेनैव अस्माकं जीवने शान्तिर्भवति इति भावः। एतत् सत्यं यः स्थितप्रज्ञः भवति सः संयमितो भवति, इन्द्रियाणि तस्य स्थिराणि भवन्ति, सः स्वकीयं लक्ष्यं प्रति धावति, बहु अनुशासितं वर्तते। अस्माभिः अनुशासितः भूत्वा लक्ष्यं स्थिरीकृत्य अग्रे एव गन्तव्यम्। मनः निर्लिप्तं भवेत्, स्थिरं भवेत्, लक्ष्यं स्थिरं भवेत्, कार्यं स्थिरं भवेत्, योगः स्थिरः भवेत्, साधना स्थिरा भवेत्। वयम् अवश्यं लक्ष्यं प्राप्स्यामः इति मतिः। नमो नमः, नमो नमः।